अथ सप्तमोऽध्यायः। अगस्त्य उवाच तीर्थमन्यत् प्रवक्ष्यामि क्षीरोदकमिति स्मृतम्। सीताकुण्डाच्च वायव्ये वर्तते गुणसुन्दरम्। पुण्यैकनिचयस्थानं सर्वदुःखविनाशनम्। पुरा दशरथो राजा पुत्रेष्टिर्नामतः। चकार विधिवद्यज्ञं पुत्रार्थं यत्र चादरात्। क्रतुं समापयामास सानन्दो भूरि दक्षिणम्। यज्ञान्ते क्रतुभुक्तत्र मूर्तिमान् समदृश्यत। हस्ते कृत्वा हेमपात्रं हविः पूर्णमनुत्तमम्। तस्मिन् हविषि संकीर्णं वैष्णवं तेज उत्तमम्। चतुर्विधं विभज्यैव पत्नीभ्यो दत्तवान् नृपः। यत्र तत्क्षीरसम्प्राप्तिः जाता परमदुर्लभा। क्षीरोदकमिति ख्यातं तत्स्थानं पापनाशनम्। उदकेनाभिव्यक्तं च उत्तमं च फलप्रदम्। तत्र स्नात्वा नरो धीमान् विजितेन्द्रिय आदरात्। सर्वान् कामान् अवाप्नोति पुत्रांश्च सुबहुश्रुतान्। आश्विने शुक्लपक्षस्य एकादश्यां जितव्रतः। तत्र स्नात्वा विधानेन दत्त्वा शक्त्या द्विजन्मने। विष्णुं सम्पूज्य विधिवत् सर्वान् कामान् अवाप्नुयात्। पुत्रान् अवाप्नुयाद्विद्धि धर्मांश्च विधिवन्नरः। तस्मात् क्षीरोदकस्थानान् नैऋते दिग्दले श्रितं। ख्यातं बृहस्पतेः कुण्डम् उद्दण्डाचण्डमण्डितम्। सर्वपापप्रशमनं पुण्यामृततरङ्गितम्। यत्र साक्षात् सुरगुरुः निवासं किल निर्ममे। यज्ञं च विधिवच्चक्रे बृहस्पतिरुदारधीः। नानामुनिगणैर्युक्तं रम्यं बहुफलप्रदम्। सुपर्णच्छायसम्पन्नं कुण्डं तत् पापि दुर्लभम्। इन्द्रादयोऽपि विबुधा यत्र स्नात्वा प्रयत्नतः मनोभीष्टफलं प्राप्ताः। सौन्दर्योदार्यतुन्दिलाः। यत्र स्नानेन दानेन नरो मुच्येत किल्बिषात्। भाद्रे शुक्ले तु पञ्चम्यां यात्रा तत्र फलप्रदा। अन्यदापि गुरोर्वारे स्नानं बहुफलप्रदम्। बृहस्पतेस्तथा विष्णोः पूजां तत्र य आचरेत् सर्वपापविनिर्मुक्तो विष्णुलोके समोदते। भवेत् बृहस्पतेः पीडा यस्य गोचरवेधतः। तेनात्र विधिवत् स्नानं कार्यं संकल्पपूर्वकम्। होमं कृत्वा गुरोर्मूर्तिः सुवर्णेन विनिर्मिता स्थित्वा जले प्रदेया वै पीताम्बरसमन्विता। वेदज्ञायाति शुचये स्नात्वा पीडापनुत्तये। होमं चकारयेत् तत्र ग्रहजाप्यविधानतः। एवं कृतेन सन्देहो ग्रहपीडा प्रणश्यति। तद्दक्षिणे मुनिश्रेष्ठ रुक्मिणीकुण्डमुत्तमम्। चकार यत् स्वयं देवी रुक्मिणी कृष्णवल्लभा। तत्र विष्णुः स्वयं चक्रे निवासं सलिले तदा।
वरप्रदानात् स्नेहेन भार्यायाः प्रगुणीकृतम्। तत्र स्नानं तथा दानं होमं वैष्णवमन्त्रकम् द्विजपूजां विष्णुपूजां कुर्वीत प्रयतो नरः। तत्र सांवत्सरी यात्रा कर्तव्या सुप्रयत्नतः। ऊर्जकृष्णनवम्यां च सर्वपापापनुत्तये। पुत्रवान् जायते वन्ध्यो यात्रां कृत्वा न संशयः। नारीभिर्वा नरैर्वापि कर्तव्यं स्नानमादरात्। भुक्त्वा भोगान् समग्रांश्च विष्णुलोके समोदते। लक्ष्मीकामनया तत्र स्नातव्यं च विशेषतः। सर्वकाममवाप्नोति तत्र स्नानेन मानवः। रुक्मिणी श्रीपतिप्रीत्यै दातव्यं च स्वशक्तितः। कर्तव्या विधिवत् पूजा ब्राह्मणानां विशेषतः। ध्येयो लक्ष्मीपतिस्तत्र शङ्खचक्रगदाधरः। पीताम्बरधरस्रग्वी नारदादिभिरीडितः। तार्क्ष्यासनो मुकुटवान् महेन्द्रादिविभूषितः। सर्वकामफलावाप्त्यै वक्षोलक्षितकौस्तुभः। अतसी कुसुमश्यामः कमलामललोचनः। एवं कृतेन सन्देहः सर्वान् कामानवाप्नुयात्। इहलोके सुखं भुक्त्वा हरिलोके समोदते। अतः परं प्रवक्ष्यामि तीर्थमन्यत् अघापहम्। कलिकिल्बिषसंहारकारकं प्रत्ययात्मकं परं पवित्रमतुलं सर्वकामार्थसिद्धिदम्। धनयक्ष इति ख्यातं परं प्रत्ययकारकं। रुक्मिणीकुण्डवायव्यदिग्दले संस्मृतं शुभम्। हरिश्चन्द्रस्य राजर्षेरासीत् तत्र धनं महत्। तस्य रक्षार्थमत्यर्थं रक्षितो यक्ष उच्चकैः। विश्वामित्रो मुनिः पूर्वं यदा चैव पराजयत्। हरिश्चन्द्रं नरपतिं राज्यसूयकरं परं। राज्यं जग्राह सकलं चतुरङ्गबलान्वितं। तद्वशे अदाच्च समुनिः धनं सकलमुत्तमम्। तद्रक्षायै प्रयत्नेन यक्षं स्थापितवानसौ। प्रमधुर इति ख्यातं प्रमोदानन्दमन्दिरम्। रक्षां विदधतस्तस्य बहुयत्नेन सर्वशः। तुतोष स मुनिर्धीमान् कदाचिद् विजितेन्द्रियः। उवाच मधुरं वाक्यं प्रीत्या परमया युतः। विश्वामित्र उवाच वरं वरय धर्मज्ञ क्षिप्रमेव विमत्सरः। भक्त्या परमया धीर सन्तुष्टोऽस्मि विशेषतः। यक्ष उवाच वरं प्रयच्छसि यदि विप्रवर्यमदीप्सितं। ममाङ्गमतिदुर्गन्धि शापाच्च नृपतेरभूत्। सुगन्धयितुं ब्रह्मर्षे तत्प्रसीद मुनीश्वर। अगस्त्य उवाच एवमुक्ते तु यक्षेण मुनिर्ध्यानस्थलोचनः। तं विविच्यानया भक्त्या अभिषेकं चकारसः। तीर्थोदकेन विधिवत् कृत्वा सङ्कल्पमादरात्। ततः सोऽभूत्क्षणेनैव सुगन्धोत्तरविग्रहः। तथा भूतः समधुरम् प्रोवाच प्राञ्जलिस्ततः। पुनः पुरस्थितो धीमान् विनयावनतस्तदा।
यक्ष उवाच त्वत्कृपाभिरहं धीर जातः सुरभिविग्रहः एतत्स्थानं यथा ख्यातिं याति सर्वज्ञ तत्कुरु त्वत्प्रसादेन विप्रर्षे तथा यत्नं विधेहि वै। अगस्त्य उवाच एवमुक्तक्षणं ध्यात्वा मुनिस्थिमितलोचनः यक्षं प्रति प्रसन्नात्मा ह्युवाच श्लक्ष्णया गिरा। विश्वामित्र उवाच प्रसिद्धिमतुलां यक्ष एतत्स्थानं गमिष्यति धनयक्षमिति ख्यातिम् एतत्तीर्थं गमिष्यति सौन्दर्यदं शरीरस्य परं प्रत्ययकारकम् यत्र स्नात्वा विधानेन दौर्गन्ध्यं त्यजति क्षणात् तत्र स्नानं प्रयत्नेन कर्तव्यं पुण्यकाङ्क्षिभिः। दानं श्रद्धा स्वशक्तिभ्यां लक्ष्मीपूजा विशेषतः तत्र स्नानेन दानेन लक्ष्मीप्रीत्यै विशेषतः। पूजयातु निधीनां च नवानामपि सुव्रत इहलोके सुखं भुक्त्वा परलोके समोदते। महापद्मस्तथा पद्मः शङ्को मकरकच्छपौ मुकुन्दकुन्दनीलाश्च खर्वश्च निदयो नव एतेषामपि कुण्डेऽत्र सन्निधिर्भविता अनघ। एतेषां तु विशेषेण पूजा बहुफलप्रदा जलमध्ये प्रकर्तव्यं निधिलक्ष्मी प्रपूजनम् अन्नं बहुविधं देयं वासांसि विविधानि च सुवर्णादि यथाशक्त्या वित्तशाठ्यं विवर्जयेत् गुप्तं दानं प्रयत्नेन कर्तव्यं सुप्रयत्नतः फलानि च सुवर्णानि देयानि च विशेषतः। कृष्णपक्षे चतुर्दश्यां स्नानं बहुफलप्रदं श्रद्धया परया युक्तैः कर्तव्यं श्रद्धयादिकम्। माघे कृष्णचतुर्दश्यां यात्रा सांवत्सरी भवेत् तत्र स्नानं पितॄणां तु तर्पणं च विशेषतः। आब्रह्मस्तम्भपर्यन्तं जगत्तृप्यत्विति ब्रुवन् अपसव्येन विधिवत् तर्पयेत् अञ्जलित्रयम्। एवं कुर्वन्नरो यक्ष न मुह्यति कदाचन अत्र स्नातो दिवं याति अत्र स्नातः सुखी भवेत्। अत्र स्नातेन ते यक्ष कर्तव्यं पूजनं पुरः त्वत्पूजनेन विधिवन् नृणां पापक्षयो भवेत्। नमः प्रमथराजेति पूजा मंत्र उदाहृतः तीर्थमध्ये प्रकर्तव्यं पूजनं श्रवणादिकम्। निधिलक्ष्म्योः तथा यक्ष तव पूजा विशेषतः। एवं यः कुरुते धीरः सर्वान् कामान् अवाप्नुयात्। धनार्थी धनमाप्नोति पुत्रार्थी पुत्रमाप्नुयात्। मोक्षार्थी मोक्षमाप्नोति तत्किं न यदिहाप्यते। यस्तु मोहान्नरो यक्ष स्नानं न कुरुते किल तस्य सांवत्सरं पुण्यं त्वं ग्रहीष्यसि सर्वशः। इति दत्त्वा वरांस्तस्मै विश्वामित्रो मुनीश्वरः अन्तर्धदे मुनिवरः तदा स च तपोनिधिः। तदा प्रभृति तत्स्थानं परमां ख्यातिमाययौ। तस्य तीर्थस्य सकला भूमिः स्वर्णविनिर्मिता
दिव्यरत्नौघखचिता समन्तात् उपशोभिता एवं यः कुरुते विद्वन् स याति परमां गतिम् तनयक्षात् उत्तरस्मिन् दिग्भागे संस्थितं द्विज वसिष्ठकुण्डं विख्यातं सर्वपापापहं सदा वसिष्ठस्य सदा तत्र निवासः सुतपोनिधेः अरुन्धती सदा यस्य वर्तते निर्मलव्रता अत्र स्नानं विशेषेण श्राद्धपूर्वम् अतन्द्रितः यः कुर्यात् प्रयतो धीमांस्तस्य पुण्यमनुत्तमम् वामदेवस्य तत्रैव सन्निधिर्वर्तते नघ वसिष्ठवामदेवौ तु पूजनीयौ प्रयत्नतः पतिव्रता पूजनीया रुन्धती च विशेषतः स्नातव्यं विधिना सम्यक् दातव्यं च स्वशक्तितः सर्वकामफलप्राप्तिः जायते नात्र संशयः अत्र यः कुरुते स्नानं स वसिष्ठसमो भवेत् भाद्रे मासि सिते पक्षे पञ्चम्यां नियतव्रतः तस्य संवत्सरी यात्रा कर्तव्या विधिपूर्विका विष्णुपूजा प्रयत्नेन कर्तव्या श्रद्धयात्र वै सर्वपापविशुद्धात्मा विष्णुलोके महीयते वसिष्ठकुण्डाद्विप्रेन्द्र प्रत्यग्दिग्दलमाश्रितं विख्यातं सागरं कुण्डं सर्वकामार्थसिद्धिदं यत्र स्नानेन दानेन सर्वकामानवाप्नुयात् पौर्णमास्यां समुद्रस्य स्नानाद्यत्पुण्यमाप्नुयात् तत्पुण्यं पर्वणि स्नातो नरश्चाक्षयमाप्नुयात् तस्मादत्र विधानेन स्नातव्यं पुत्रकाङ्क्षया आश्विने पौर्णमास्यां तु विशेषात् स्नानमाचरेत् एवं कुर्वन्नरो विद्वान् सर्वपापैः प्रमुच्यते अत्र स्नात्वा नरो दत्त्वा यथाशक्त्या दिवं व्रजेत् सागरान्नैऋते भागे योगिनी कुण्डमुत्तमम् यत्रासते 64 योगिन्यो जलसंस्थिताः सर्वार्थसिद्धिदाः पुंसां स्त्रीणां चैव विशेषतः परसिद्धिप्रदाः सर्वाः सर्वकामफलप्रदाः आश्विने शुक्लपक्षस्य अष्टम्यां च विशेषतः स्नातव्यं च प्रयत्नेन योगिनी प्रीतये नृभिः अत्र स्नानं तथा दानं सर्वं सफलतां व्रजेत् यक्षिणी प्रभृतयः सिद्धाः भवन्त्यत्र न संशयः योगिनी कुण्डतः पूर्वमुर्वशी कुण्डमुत्तमम् यत्र स्नातो नरो विद्वान् उर्वशीं दिवि संश्रयेत् पुरा किल मनुर्धीरो रैभ्यो नाम तपोधनः चचार हिमवत्पार्श्वे निराहारो जितेन्द्रियः तत्तपो विपुलं दृष्ट्वा भीतस्सुरपतिस्तदा उर्वशीं प्रेषयामास तपो विघ्नाय चादरात् ततः सा प्रेषिता तेन आजगाम गजगामिनी उवास हिमवत्पार्श्वे रैभ्याश्रममनुत्तमम् वनफुल्ललताकुञ्जे मञ्जुकूजद्विहङ्गमे किन्नरीकेलिसङ्गीततिमिताङ्गकुरङ्गके पुन्नागकेशराशोकछिन्नकिञ्जल्कपिञ्जरे कल्पिते काञ्चनगिरौ द्वितीय इव वेधसा सा बभौ कान्तिसर्वस्वकोशः कुसुमधन्वनः उर्वश्यनल्पसामान्यलावण्यामृतवाहिनी अङ्गप्रभासुवर्णेन
सितमौक्तिकशोभिता तारुण्यरुचिरत्वेन तारुण्येन विभूषिता विलोमलोचनापाङ्गतरङ्गधवलत्विषा नवपल्लवसच्छायं कल्पयन्ती निजाधरम् कर्णोपलम्भिसङ्घृष्य भृङ्गाढ्य चूतमञ्जरी सुधागर्भसमुद्भूता पारिजातलता यथा तनुमध्या पृथुश्रोणिः वर्णोद्भिन्नपयोदरा निश्शाणितशरस्यैव शक्तिः कुसुमधन्वनः अपश्यदाश्रमे तस्मिन् मुनिरायतलोचनाम् नयनानलदाहेन विदग्धेन मनोभुवा त्रिनेत्रवञ्चनायैव कल्पितां ललनातनुम् तामाश्रमलता पुष्पकाञ्चीरचितकुण्डलां विलोक्यतां विशालाक्षीं मुनिर्व्याकुलितेन्द्रियः बभूव रोषसंतप्तः शशाप च बहुज्वलन् रैभ्य उवाच कुरूपताम्रजक्षिप्रं यात्वं सौन्दर्यगर्विता समागता तपो विघ्नहेतवे मम सन्निधौ अगस्त्य उवाच इति शप्ता रुषा तेन मुनिना सा शुभेक्षणा उवाच वनिता भूत्वा प्राञ्जलिर्मुनिमादरात् उर्वश्युवाच भगवन् मे प्रसीद त्वं पराधीना यतस्त्वहं त्वच्छापस्य कथं मुक्तिः भविता नियतव्रत रैभ्य उवाच अयोध्यायामस्ति तीर्थं पावनं परमं महत् तत्र स्नानं कुरुष्वाद्य सौन्दर्यं परमाप्नुहि त्वन्नाम्नैव च विख्यातिं तोयं यास्यति तद्ध्रुवम् अगस्त्य उवाच एवं सा विप्रवचसा विदधे सर्वमादरात् सुन्दरी सा भवत्क्षिप्रं तत्स्थानं ख्यातिमाययौ अत्र स्नानं मुनिश्रेष्ठ यः कुर्यात् विधिवज्जनः सौन्दर्यं परमं तस्य भवेत् तत्र न संशयः भाद्रे शुक्लतृतीयायां यात्रा संवत्सरी भवेत् विष्णुरत्र जनैः पूज्यः सर्वकामार्थसिद्धये एवं कुर्वन्नरो विद्वान् विष्णुलोके वसेत् सदा नरो वा यदि वा नारी सर्वान् कामान् अवाप्नुयात् घोषार्ककुण्डं परमम् उर्वशीकुण्डदक्षिणे वर्तते मुनिशार्दूल सर्वपापापहं सदा यत्र स्नानेन दानेन सूर्यलोके महीयते एतत्तीर्थस्य सदृशं नापरं विद्यते क्वचित् व्रणीकुष्ठीदरिद्री वा दुःखाक्रान्तोऽपि यो नरः करोति विधिवत् स्नानं सर्वान् कामान् अवाप्नुयात् रविवारे विशेषेण कर्तव्यं स्नानमादरात् भाद्रे मासि तथा माघे शुक्लषष्ट्यां प्रयत्नतः कर्तव्यं विधिवत् स्नानं सूर्यलोकाभिकाङ्क्षया पौषे मासि तथा स्नानं सूर्यवारे विशेषतः सप्तम्यां रवियुक्तायां स्नानं बहुफलप्रदम् घोषाभिदो भवत्पूर्वं सूर्यवंशे नरेश्वरः समुद्रमेखलामेकः पृथिवीं समपालयत् यस्य कीर्त्या प्रकाशन्ते त्रिलोकीमण्डलानि वै यः प्रतापात् स्फुरन् भाति प्रभाकरैवापरः
प्रचण्डतरदोर्दण्डखण्डितारातिमण्डलः स कदाचित् प्रजापालो मन्त्रिविन्यस्तभूतलः बभ्राममृगयासक्तो वनेति गहनद्रुमे स राजा पूर्वजन्मोत्थ पापैरशुभसूचकैः कृमिव्याप्तकराम्भोजः सुन्दरोऽपि गतस्मयः मृगयायाम् अभूत् एकः कदाचित् पर्यटन् वने वराहसिंहहरिणान् निघ्नन् गच्छन्नितस्ततः तृषाक्रान्तो म्लानतनुः सरोपश्यत् पुरो नृपः ददर्श तत्र च मुनीन् स्नानसन्ध्यादितत्परान् ततो विधिवत् आचम्य स्नानं चक्रे नरेश्वरः ततो दिव्यशरीरोऽभूत् आनन्दामलमानसः मुनिभिः तीर्थमाज्ञाय चक्रे सूर्यस्तुतिं प्रियाम् राजोवाच भगवन् देवदेवेश नमस्तुभ्यं चिदात्मने नमः सवित्रे सूर्याय जगदानन्ददायिने प्रभागेहाय देवाय त्रयीभूताय ते नमः विवस्वते नमस्तुभ्यं योगज्ञाय सदात्मने पराय परमेशाय त्रिलोकीतिमिरच्छिदे अचिन्त्याय सदा तुभ्यं नमो भास्कर तेजसे योगप्रियाय योगाय योगज्ञाय सदा नमः ओंकाराय वषट्कार रूपिणे ज्ञानरूपिणे यज्ञाय यज्ञमानाय हविषे ऋत्विजे नमः रोगघ्नाय स्वरूपाय कमलानन्ददायिने अतिसौम्यातितीक्ष्णाय सुराणां पतये नमः सत्राशाय नमस्तुभ्यं भक्तत्राय प्रियात्मने प्रकाशकाय सततं लोकानां हितकारिणे प्रसीद प्रणतायाद्य मह्यं भक्तिकृते स्वयम् अगस्त्य उवाच इत्येवं ब्रुवतस्तस्य सप्रसन्नो रविस्वयम् आविर्बभूव सहसा भक्तस्य प्रियकाम्यया उवाच मधुरं वाक्यं प्रश्रयानतमूर्धजं रविरुवाच वरं वरय राजेन्द्र प्रसन्नोऽस्मि तवाग्रतः ददामि तद्वरं तेद्य यत्त्वया मनसेप्सितम् राजोवाच भगवन् भास्करानन्त प्रयच्छसि वरं यदि मन्नाम्ना कृतमूर्तिस्थे तिष्ठत्वत्र सदा विभो रविरुवाच एवमस्तु मनुष्येन्द्र तव वाञ्छा मनोहरा एतत् स्तोत्रं त्वयोक्तं मे ये पठिष्यन्ति मानवाः तेभ्यस्तुष्टः प्रदास्यामि सर्वान् कामान् नरेश्वर एतत् स्थानं परां ख्यातिं त्वन्नाम्ना यास्यति क्षितौ सर्वान् कामान् अवाप्नोति योऽत्र स्नानं समाचरेत् मद्भक्तेन सदा राजन् कर्तव्यं स्नानमत्र वै यं यं कामम् ईहेच्छेत तं तं कामम् अवाप्नुयात् अगस्त्य उवाच इति दत्त्वा वरं देवः कृपया परयायुतः भास्वान् सहस्रकिरणः तदान्तर्धानमाययौ राजा भास्कर देहोत्थां रविमूर्तिम् अनुत्तमां तत्र संस्थापयामास पूजयामास च स्वयं घोषार्ककुण्डं तन्नाम्ना तत्र ख्यातिं जगामः यत्र स्नानान्नरो राजन् सूर्यलोके वसेत् सदा इति रुचिरविधानैस्तूर्णमादित्यमूर्तिं विमलपरमभक्त्या पूजयित्वादरेण
तद् अमृतमयकुण्डे स्नानमादौ विधाय प्रचुरविमलकीर्तिः सूर्यलोके वसेत् सः इति श्रीस्कान्दे महापुराणे एकाशीतिसाहस्र्यां संहितायां द्वितीये वैष्णवखण्डे अयोध्यामाहात्म्ये बृहस्पतिकुण्ड रुक्मिणीकुण्ड धनयक्षतीर्थ वशिष्ठकुण्ड सागरकुण्ड योगिनीकुण्ड उर्वशीकुण्ड घोषार्ककुण्ड माहात्म्यवर्णनं नाम सप्तमोऽध्यायः।